अथ योग मनो विज्ञान दर्शनम् पातंजल योग सूत्र पाठः प्रथमोध्यायः अथ समाधिपादः। अथ योगानुशासनम् अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपेव स्थानम् तदा द्रष्टुः स्वरूपेव स्थानम् वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपातिवस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनातमो वृत्तिर्निद्रा अभावप्रत्ययालम्बनातमो वृत्तिर्निद्रा अनुभूतविषयासं प्रमोषस्मृतिः अभ्यासवैराग्याभ्यान्तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञावैराग्यम् दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञावैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यं वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वस्य
संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानां भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मपिपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः क्लेशकर्मपिपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं सपूर्वेषामपि गुरुः कालेनानवच्छेत तस्य वाचकः प्रणवः तच्जपस्तदर्थभावनं ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च भूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेन्दरायाः व्याधिस्ध्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेन्दरायाः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसः भुवः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसः भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम्
प्रचर्दन विधारणाभ्यामा प्राणस्य प्रच्छर्दन विधारणाभ्याम वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थिति निबंधिनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थिति निबंधिनी विशोका वा ज्योतिष्मति विशोका वा ज्योतिष्मति गीतराग विषयं वा चित्तं गीतराग विषयं वा चित्तं स्वप्न निद्रा ज्ञानालंबनं वा स्वप्न निद्रा ज्ञानालंबनं वा यथाभिमत ध्यानात्वा यथाभिमतध्यानात्वा परमाणु परममहत्त्वान्तोऽस्य वशीकारः परमाणु परममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणिर्ग्रहीत्री ग्रहण तत्तञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्ग्रहीत्री ग्रहणग्राहेषु तत्स्थ तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्ये वार्थमात्रनिर्भासा निर्वितर्का स्मृतिपरिशुद्धौ निर्बीजसमाधिः।
प्रथमोध्याय समाप्त।